पञ्चषष्टितमः सर्गः चूडामणिप्रदानं ततः प्रश्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमतसीताय प्रवक्तुमुपचक्रमुः रावणान्तःपुरे रोधं राक्षसीभिश्च तर्जनं रामे समनुरागं च यश्चायं समयकृतः एतदाख्यान्ति ते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा रामस्तुत्तरमब्रवीत् क्व सीता वर्तते देवी कथं च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीं प्रति वानराः रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तं सीतावृत्तान्तकोविदं श्रुत्वा ते वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यन्यः सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र दृष्टा मया सीता रावणान्तःपुरे सति सन्न्यस्य त्वयि जीवन्ति रामा राम मनोरथम् दृष्टा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिः रक्षिता प्रमदावने दुःखमापद्यते देवी तथा दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरादीना त्वयि चिन्तापरायणा अथ शय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणात् विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुत्स्थः त्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिं शनैः कीर्तयता नग सा मया नरशार्दूल विश्वासमुपपादिता ततः सम्भाषिता देवी सर्वमत्तं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिम् उपागता नियतः समुदाचारो दत्तिश्चास्यास्तथा त्वयि एवं मया महाभागा दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभा अभिज्ञानं च मे दत्तं यथावृत्तं तवान्तिके चित्रकूटे महाप्राज्ञ वायसं प्रति राघव विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया अखिलेनेह यदृष्ट इति मामाह जानकी अयं चास्मे प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवं सुग्रीवस्योपशृण्वतः एष चूडामणिः श्रीमान् मया सुपरिरक्षितः मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः एष निर्यातितः श्रीमान् मया ते वारि सम्भवः एतं दृष्ट्वा प्रमोदिष्ये व्यसने त्वां निवानघ जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी धर्मचारिणी रावणान्तःपुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मयाख्यातं सर्वं राघव यद्यथा सर्वथा सागरजले सन्तार प्रविधीयताम् तौ जाताश्वासौ राजपुत्रौ विदित्वा तथा विज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वम् एवानुपूर्व्याद्वाचा सम्पूर्णं वायुपुत्र शशंस इति श्रीमद् रामायणे सुन्दरकाण्डे पञ्चषष्टितमः सर्गः षड्षष्टितमः सर्गः सीताभाषितप्रश्नः एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररोद स लक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवशोककर्षितः
नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदम् अब्रवीत् यथैव धेनुः श्रवति स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धमधिकं मूर्ध्नि शोभते अयं हि जलसम्भूतो मणिसज्जनपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः अद्यास्य दर्शनेनाहं प्राप्तां तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिव तोयेन सिञ्चन्ति वाक्यवारिणा इतस्तु किं दुःखतरं यदिमं वारि सम्भवं मणिं पश्यामि सौमित्रे वैदेहीमागतं विना चिरं जीवति वैदेही यदि माशं धरिष्यति न जीवेयं क्षणमपि विना तामसि ते क्षणां नय मामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिम् उपलभ्य च कथं सा मम शुश्रोणि भीरुः सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्र इवाम्बुदैः आवृतं वदनं तस्य न विराजति राक्षसैः किमाह सीता हनुमन्स तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये देशजेनातुरो यथा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे इति श्रीमद् रामायणे सुन्दरकाण्डे षष्टितमः सर्गः।